सूर्यसूक्तं नमो मित्रस्य वरुणस्य चक्षसे महो देवाय तद्रुतं सपर्यत दूरे दृशें देवजाताय केतवे दिवसुरपुत्राय सूर्याय शंसत स मां सत्योक्तिः परिपातु विश्वतो दावा च यत्र ततनन्न हानि च विश्वमन्यन्ति विशते यदेजति विश्वाहापो विश्वाहोदेति सूर्यः न ते अदेवः प्रतिवो न वासते यदेत शोभिः पतरैरतर्यसि प्राचीनमन्यदनु वर्तते रज उदन्येन ज्योतिषा यासि सूर्य येन सूर्यज्योतिषा बाधसे तमो जगच्च विश्वमुदिरैरशि भानुनां तेनास्मदिश्वा मणिरामनाहुतिमपामीवामप दुष्वप्रसुव विश्वस्य हि प्रेषितो रक्षसि व्रतमहेलयन्नच्चरसि स्वदा अनु यदद्यत्वां सूर्योपब्रवामहैतं नो देवा अनु मंसीरत ऋतुं तं नो दावा पृथ्वी तन्न आप इन्द्रः शृण्वतु मरुतो हवं वचः मा शूने भूमसूर्यस्य सदृशि भद्रं जीवतो जरणामशीमहि विश्वाहां त्वां सुमनसं सूच्यचक्षसः प्रजावतो अनमीवा अनागसः उद्यतं त्वां मित्रमहो दिवे दिवे जोग्जीवाः प्रति पश्येम सूर्य महि ज्योतिर्बिभ्रत त्वां विचक्षण भास्वत चक्षुषेच्च चुषेमयः आरोहतं बृहतः पादसस्परि वयं जीवाः प्रति पश्येम सूर्य यस्य ते विश्वा भुवनानि केतुना प्रचेरते निच विशन्ते अक्तुभिः अनागास्वेनं हरिकेश सूर्याग्राहानो वस्य सावस्य सोदिः शं नो भव चक्षसा शं नो अहा शं भानुना शं हिमा शं गृणेनं यथा शमध्वच मसद्धुरेणे तत्सूर्यद्रविणं देहि चित्रम् अस्माकदेवा उभयाय जन्मने शर्म यच्छत द्विपदे चतुष्पदे अदत् पिबद्ध जयमानमाशितं तदस्मे शं योररपो ददाथन यद्वो देवाश्च कृमजिह्नयां गुरुमनसो वा प्रयुति देवहेलनम् अरावा यो नो अभि दुच्छनायते तस्मितदेनो वसवो निदेतन ॐ शान्ति शान्ति शान्तिः।